स्वागतम्। अहमस्मि गायत्री। भवन्तम् अभिवादये। प्रधानवार्ताः। ट्रम्प शुल्कः नीतिरहितः, भारतस्य निशितविमर्शः, राष्ट्रहितपालनमेव मुख्यलक्ष्यमिति भारतम्। प्रधानमन्त्रिणः सूर्यघर योजना उत्तरोत्तरं सफलतां प्राप्नोति। विश्वसंस्कृतप्रतिष्ठानस्य नेतृत्वे संस्कृतसप्ताहाचरणं सम्पन्नम्। एम्.एस्. स्वामिनाथस्य जन्मशताब्दसम्मेलनं सम्पन्नम्। वार्ताः विस्तरेण। विश्वसंस्कृतप्रतिष्ठानस्य नेतृत्वे संस्कृतसप्ताहाचरणं सम्पन्नम्। संस्कृतभारत्याः केरलप्रान्तीयविभागस्य विश्वसंस्कृतप्रतिष्ठानस्य कार्यकर्तृत्वे संस्कृतदिनाचरणस्य आशंसतया संस्कृतसप्ताहाचरणम् आयोजितम्। ऑगस्ट 6 दिनाङ्कतः 12 दिनाङ्कपर्यन्तं प्रतिदिनं यूट्यूब प्रणालीद्वारा विभिन्नविषयेषु संस्कृतविचारसभाः सम्पन्नाः। एकं प्रतिवेदनम्। प्रथमे दिने संस्कृतसप्ताहः किमर्थम् इत्यस्मिन् विषये सभा प्रचलिता। कोलकाता विश्वविद्यालयस्य प्राचार्यः डॉक्टर कमल किशोर मिश्रः विषयेऽस्मिन् भाषणम् अकरोत्। भारतचेतनायाः विकासं कुर्वन्ती संस्कृतभाषा इदानीमपि राष्ट्रस्य अखण्डतायै एकीकरणाय च आवश्यकीति सः प्रोक्तवान्। आगस्ट 7 दिनाङ्के गुरुवासरे संस्कृतं भारतीय विज्ञान परम्परा च इत्यस्मिन् विषये चिन्मया इंटरनेशनल फाउंडेशन संस्थायाः अध्यक्षा डॉक्टर गौरी माहुलीकरः विचारसत्रं चालितवती। भारतस्य विज्ञान परम्परा भौगोलिकतले सर्वोत्कृष्टता भजते। भारतस्य विज्ञानक्षेत्राणां स्रोतः संस्कृतभाषा भवतीति तया प्रस्तुतम्। अन्तिमदिने मंगलवासरे संस्कृतम् एकतायाः सन्देशः इत्येवं विषयेषु विचारसत्राणि सम्पन्नानि। ट्रम्प शुल्कः नीतिरहितः, भारतस्य निशितविमर्शः, राष्ट्रहितपालनमेव मुख्यलक्ष्यमिति भारतम्। दण्डशुल्कं विधातुं डोनाल्ड ट्रम्पस्य निर्णयं तीक्ष्णभाषया विमर्श्य भारतम्। विपणिविषयान् ट्रम्पस्य 40,000 कोटि जनानां ऊर्जसुरक्षा दृढीकरणं चालक्ष्य एव भारतेन रष्या राष्ट्रात् तैलेन्धनस्य आनयनमिति विदेशकार्यमन्त्रालयेन स्पष्टीकृतम्। इतरराष्ट्राण्यपि तेषां राष्ट्रहितं संरक्षितुं प्रक्रमाः स्वीकृताः सन्ति। तादृशे प्रकरणे US राष्ट्रस्य अधिकशुल्कः नीतिरहितः, दौर्भाग्यकरः, अहेतुकः इति च मन्त्रालयवक्तृभिः उक्तम्। प्रधानमन्त्रिणः सूर्यघर योजना उत्तरोत्तरं सफलतां प्राप्नोति। राष्ट्रियकल्याणं पुरस्कृत्य प्रधानमन्त्रिणा आरब्धा प्रधानमन्त्री सूर्यघर मुक्तविद्युत् योजना महता वेगेन देशेऽस्मिन् अग्रे सरति इति केन्द्रसर्वकारेण विज्ञापितम्। 14,2000 फेब्रुवरी मासे प्रारब्धायाः अस्याः योजनायाः मुख्यं लक्ष्यमस्ति यत् 2026-27 वित्तीयवर्षाभ्यन्तरे राष्ट्रस्य कोटिपरिमितेषु गृहेषु सौरोर्जप्रणाल्याः संस्थापनं कार्यमिति। गृहेषु 1 किलोवाट्तः 3 किलोवाट् क्षमतायुक्तानां यन्त्राणां संस्थापनाय 30,000तः 78,000 रूप्यकाणि पर्यन्तम् अनुदानं प्रदीयते। अद्यतनवृत्तानुसारं 58 लक्षाधिकेषु प्राप्तनिवेदनेषु 70% गृहेषु सौरोर्ज संस्थापनकार्यं पूर्तिमगमत्। राज्येषु च महाराष्ट्रराज्यं, गुर्जरप्रदेशः, उत्तरप्रदेशश्च क्रमशः प्रथम, द्वितीय, तृतीय स्थानेषु विराजन्ते। विज्ञाः शास्त्रज्ञाश्च अभिप्रयन्ति यत् एतेन सौरोर्ज प्रसारेण न केवलं गृहस्थानां विद्युद्वयभारो लघु भविष्यति अपितु पर्यावरणहानिकरस्य अंगाराम्लवायोः उत्सर्जनमपि नियन्त्रितं भविष्यति। डॉक्टर एम्.एस्. स्वामिनाथस्य जन्मशताब्दसम्मेलनं सम्पन्नम्। भारतीय हरितान्दोलनस्य पितेति प्रख्यातस्य 23-2000 वर्षे दिवङ्गतस्य कृषिवैज्ञानिकस्य डॉक्टर एम्.एस्. स्वामिनाथस्य जन्मशताब्दीमनुबन्ध्य आयोज्यमानम् अन्ताराष्ट्रिय सम्मेलनं ऑगस्ट 9 दिनाङ्के सम्पन्नम् अभवत्। मेलनस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी अकरोत्।
നാഷണൽ അഗ്രികൾച്ചറൽ ആൻഡ് സയൻസ് കോംപ്ലക്സ് ഇത്യത്ര ആसीत् मेलनम् नित्यहरितान्दोलनं जैवसन्तोषाय मार्गः इत्यासीत् मेलनस्य मुख्यविषयः। राष्ट्रान्तरादपि बहवः वैज्ञानिकाः भागं स्वीकृतवन्तः। विशेषवार्ता विश्वसंस्कृतदिवसनिमित्तं क्रिकेट् क्रीडकः श्रीमन् अनिल कुम्बळे महोदयः तथा श्रीमती चेतना कुम्बळे भगिनी च शुभाशयान् दत्तवन्तौ। सर्वेभ्यः नमस्कारः। सर्वेभ्यः विश्व संस्कृत दिनस्य संस्कृत सप्ताहस्य च हार्दाः शुभकामनाः। संस्कृत भाषा ज्ञानभाषा अस्ति, किन्तु बहु कठिना नास्ति। स्वल्पेन प्रयत्नेन वयं संस्कृतेन सम्भाषणं कर्तुं शक्नुमः। संस्कृतम् अस्माकम् अभिमानस्य विषयः। संस्कृतेन भारतस्य एकात्मता रक्षिता भवति। अस्माकं परम्पराम् अवगन्तुं संस्कृतम् अनिवार्यम्। मेधाशक्तिः स्मरणशक्तिः च संस्कृतेन वर्धते। अतः सर्वे अपि संस्कृतस्य अध्ययनम् अवश्यं कुर्वन्तु इति निवेदनम्। सम्प्रति वार्तायाः 20+100तमं सोपानम् अत्र सम्पद्यते। अधिकवार्तायै अस्माकं जालपुटं सन्दृश्यताम्। पुटसङ्केतः www.samprativarta.in। शुभं भूयात्।